मुनित्रयं नमस्कृत्य तदुक्ति परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। यः अन्यारादितरर्थे दिक्शब्दाञ्चूत्तरपदाजाहि इति सूत्रम् अधीतं महोदय, मम एकः प्रश्नः वर्तते। एतत् किम्? एतत् सूत्रे पदाजाहि युक्ते एतस्य अर्थः किम् अस्ति? अञ्चूत्तरपद आच् आहि इति पदच्छेदः खलु। आच् आहि आच् इति दक्षिणादाच् इति सूत्रेण आच् इति प्रत्ययः विधीयते। दक्षिणा इति शब्दः निष्पद्यते। दक्षिणा इति आकारान्तम् अव्ययम्। दक्षिणा इति आकारान्तस्त्रीलिङ्गः अपि अस्ति, सः अपरः। दक्षिणा इति अत्र अव्ययम्। आहि इति दक्षिणाहि इति शब्दः। आहि नाम किम्? आहि इति प्रत्ययः। आहि च दूरे इति सूत्रेण दूरार्थे आहि इति प्रत्ययः विधीयते। तद्धितप्रत्ययः अयम्। आच् इति दक्षिणार्थे एवं च आहि इति दूरे अर्थे। आच् इति अदूरे अर्थे, आहि इति दूरे अर्थे। दक्षिणादाच् इति सूत्रेण आच् प्रत्ययः। आहि च दूरे इति सूत्रेण दक्षिणशब्दादेव आहि प्रत्ययः। दक्षिणा इत्युक्ते दक्षिणस्यां दिशि किञ्चित् दूरे इत्यर्थः, नाम समीपे। दक्षिणाहि इत्युक्ते दक्षिणस्यां दिशि दूरे इत्यर्थः। दक्षिण दिशा की ओर दूर में, दक्षिण दिशा की ओर पास में, एवं दक्षिणा शब्दस्य पास में, दक्षिणा ही शब्दस्य दूर में। आच् आहि। अस्तु महोदय। आच् इति प्रत्ययः, आहि इति प्रत्ययः। अञ्चूत्तरपदाजाहि युक्ते, अञ्चूत्तरपद आच् आहि एतैः युक्ते पंचमी भवति इत्यर्थः। पंचमी विभक्ति विधीयते। अस्तु महोदय, अधुना अवगतम्। एवम्। अद्य अपपरिवर्जने इति कर्मप्रवचनीयसंज्ञा आरभ्यते। द्वितीया विभक्तिप्रकरणे कर्मकारकप्रकरणे अपि कर्मप्रवचनीयसंज्ञाः उक्ताः। अपादानप्रकरणे पंचमी विभक्तिप्रकरणे अपि कर्मप्रवचनीयाः विधीयन्ते। कर्मप्रवचनीय इति काचित् संज्ञा। कर्मप्रवचनीयाः इत्यधिकारे काश्चन संज्ञाः, नाम कानिचन सूत्राणि विहितानि सन्ति। तत्र कार्यं भिन्नं। क्रिया अस्ति तर्हि क्रियाजनकं कारकम् इति भिन्नं। किञ्चित् पदं समीपीकृत्य काचित् विभक्तिः विधीयते, उपपदविभक्तिः इति सः विषयः भिन्नः। एवं कर्मप्रवचनीयविभक्तिः, उपपदविभक्तिः, कारकविभक्तिः इति कारकप्रकरणे अथवा विभक्तिप्रकरणे विषयत्रयमस्ति। अत्र पंचमी प्रकरणेपि कर्मप्रवचनीयविषयः अस्ति। तत्र आद्यं सूत्रमस्ति अपपरिवर्जने। एतौ वर्जने कर्मप्रवचनीयौ स्तः इति सूत्रार्थः। अपपरिवर्जने इति पदद्वयमस्ति अस्मिन् सूत्रे। अपश्च परिश्च अपपरी इति द्वन्द्वसमासः, नाम अपशब्दः परिशब्दः इत्यर्थः। अनयोः अपपरि इति शब्दयोः कः अर्थः इति चेत् वर्जनं, त्यक्त्वा, त्यागः इत्यर्थः।
अपपरी इति संज्ञिवाचकं पदं, कर्मप्रवचनीयाः इति अधिकारः अस्ति, अतः संज्ञाधिकारः सः, कर्मप्रवचनीय इति संज्ञा। एवञ्च एतौ अपपरी शब्दौ वर्जने अर्थे यदि भवतः तदा कर्मप्रवचनीय संज्ञा भवति इति तात्पर्यम्। कर्मप्रवचनीय संज्ञा भवति अपपरयोः चेत् का विभक्तिः इति चेत् पञ्चम्यपाङ् परिभिः इति उच्यते। पञ्चमी अपाङ् परिभिः, आङ् इति मध्ये वर्तते, तस्य विषये अग्रे सूत्रं वर्तते। अपपरि, अपपरि वर्जने खलु पूर्वमुक्तम्, अतः अपपरि अस्ति चेत् अनेन सूत्रेण पञ्चमी। एतैः कर्मप्रवचनीयैः योगे पञ्चमी स्यात्। अपपरि इत्यनयोः शब्दयोः कर्मप्रवचनीय संज्ञा उक्ता। कदा? यदि वाक्ये वर्जनम् इत्यर्थः, त्यक्त्वा इत्यर्थः यदि भासते तदा अपपरयोः कर्मप्रवचनीय इति काचित् संज्ञा उक्ता। कर्मप्रवचनीय संज्ञा भवति चेत् का विभक्तिः इति चेत् कर्मप्रवचनीयैः योगे पञ्चमी स्यात्, पञ्चमी विभक्तिः भवति। उदाहरणम् अपहरेः परिहरेः संसारः, अपहरेः संसारः, परिहरेः संसारः, नाम हरिं वर्जयित्वा संसारः। अप इत्यस्यापि वर्जयित्वा इत्यर्थः, परि इत्यस्यापि वर्जयित्वा इत्यर्थः। तत्र परिशब्दस्य अपशब्दस्य च सम्बन्धः हरिशब्देन सह वर्तते। अतः हरिशब्दात् अनेन पञ्चम्यपाङ् परिभिः इति सूत्रेण अपपरि इत्येताभ्यां कर्मप्रवचनीयाभ्यां योगे हरिशब्दस्य पञ्चमी भवति। अतः हरेः, अपहरेः, परिहरेः संसारः, नाम हरिं त्यक्त्वा संसारः। हरेः संसारो नास्ति, हरिं त्यक्त्वा संसारः इत्यर्थः। परिरत्र वर्जने, परिः अत्र वर्जने, यतोहि परिशब्दस्य अनेके अर्थाः सन्ति उक्ताः। तत्र द्वितीयाविभक्तिप्रकरणे परिशब्दस्य अनेके अर्थाः उक्ताः। अत्र सूत्रे परिशब्दस्य वर्जनम् इत्यर्थः। अतः वर्जनम् इत्यर्थे यदि परिशब्दः अस्ति तदा एव अनेन सूत्रेण पञ्चमी विभक्तिः भवति इति तात्पर्यम्। लक्षणादौ तु हरिं परि, यदि परिशब्दस्य अर्थः लक्षणम्, इत्थम्भूताख्यानं, भागः, वीप्सा एवं रूपेण अर्थाः यदि सन्ति तर्हि लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति सूत्रेण कर्मप्रवचनीयसंज्ञायां कर्मप्रवचनीययुक्ते द्वितीया भवति। अतः हरिं परि इति। तत्र परिशब्दस्य वर्जनार्थत्वं नास्ति, लक्षणाद्यर्थत्वं वर्तते, इत्थम्भूताद्यर्थत्वं विद्यते। तद्वितीयाप्रकरणे भवन्तः अधीतवन्तः अथवा अध्येष्यन्ते अग्रे। इदानीं केवलम् एतावदेव। लक्षणादिः अर्थः यदि परिशब्दस्य वर्तते तर्हि पञ्चमी न भवति, यतोहि अपपरि वर्जने, वर्जनार्थे यदि परिशब्दः वर्तते तदा एव अनेन सूत्रेण पञ्चम्यपाङ् परिभिः इति पञ्चमी विभक्तिर्भवति। अन्यथा कर्मप्रवचनीयुक्ते द्वितीया इति द्वितीया विभक्तिर्भवति। हरिं परि इत्यादि रूपाणि सिद्ध्यन्ते। पञ्चमी अपाङ् परिभिः इति अस्ति। तत्र आङ् इति विषये अग्रे उच्यते। अतः महोदय, हाँ, हरिं परि इत्यत्र परिशब्दस्य अर्थः कः? तत्र लक्षणं,
इत्थं भूताख्यानं भागः वीप्सा इत्याद्यर्थः स्वीकर्तुं शक्यते। लक्षणाद्यर्थः सन्दर्भानुसारं लक्ष्यलक्षणभावः अथवा इत्थं भूतम् इत्थं भूताख्यानमपि स्वीकर्तुं शक्यते। हरिं परि नाम मुख्यार्थः न हि लक्षणार्थं लक्षणमिति अत्र भिन्नं लक्ष्यलक्षणभावः इति। इदानीम् उदाहरणार्थं वदामि, पर्जन्यः जपम् अनुप्रावर्षत्। कर्मप्रवचनीय संज्ञा अभवत् वा? द्वितीया विभक्ति प्रकरणे एव अस्ति, प्रायशः न अभवत् इति मन्ये खलु? महोदय ओके, कर्मप्रवचनीय संज्ञा यदा आरभ्यते तदा स्पष्टतया इतोपि भवति। इदानीं पर्जन्यः जपम् अनुप्रावर्षत्। पर्जन्यः इत्युक्ते वृष्टिः। वृष्टिः कदा अभवत् इति चेत् जपमनु, जपः यदा क्रियते स्म, पर्जन्यजपः यदा क्रियते स्म तदा वृष्टिः अभवत्। तर्हि वृष्टिः इति लक्ष्यं, लक्षणं किं जपः? तर्हि लक्ष्यलक्षणभावः अस्ति। लक्षणं नाम कारणम् इति चिन्तयतु, लक्ष्यं नाम कार्यम् इति चिन्तयतु। लक्षणं अस्तु, जपः, जपः कृतः इति हेतोः पर्जन्यः वृष्टिः अभवत्। तादृशः लक्ष्यलक्षणभावः, कार्यकारणभावः इति वा। अस्तु, हरिं परिभक्तः इति। हरिं परिभक्तः, हरिं परिभक्तः वरं प्राप्तवान् इति यत्किमपि। भक्तः हरेः ध्यानादिकं कृतवान्, तर्हि सः वरादिकं प्राप्तवान् अथवा यत्किमपि अभीष्टमस्ति तत् प्राप्तवान् इति वा। अथवा भजनं कृत्वा कृत्वा सः हरिस्वरूपमेव प्राप्तवान्, तर्हि हरिं परिभक्तः इति इत्थं भूताख्याने अर्थेपि वक्तुं शक्यते। एते अर्थाः तत्र द्वितीयप्रकरणे आगच्छन्ति। अत्र तावत् वर्जनं त्यक्त्वा इत्यर्थः परिशब्दस्य विवक्षितः। अतः अपहरेः नाम हरिं वर्जयित्वा, हरिं त्यक्त्वा संसारः इत्यर्थः विवक्षितः। तदा अनेन सूत्रेण पञ्चमी एव भवति। अतः परिहरेः संसारः इत्यनेन हरिं वर्जयित्वा संसारः इति ज्ञायते। हरिं परि इति वदामः तर्हि लक्षणाद्यर्थः भासते इति विभक्त्या, भिन्नविभक्त्या, भिन्नभिन्नविभक्त्या भिन्नः भिन्नः अर्थः अस्माभिः ज्ञातुं शक्यते। तदेव अत्र विभक्ति कः? विभक्तिः पञ्चमी अस्ति, हरेः इति पञ्चमी अस्ति खलु? पञ्चमी। परीति कर्मप्रवचनीयस्य योगे हरिशब्दस्य पञ्चमी, अतः हरेः इति, न तु षष्ठी। धन्यवादः। परिहरेः संसारः, अपहरेः संसारः, हरिं वर्जयित्वा संसारः। संसार इति शब्दस्य व्यवहारः हरिं वर्जयित्वा भवति। हरेः प्राप्तिः इत्युक्ते मोक्षप्राप्तिः, हरेः सायुज्यम् इत्युक्ते मोक्षः इत्यर्थः। अतः हरेः संसारो नास्ति। हरेः संसारः लक्ष्मीः अस्ति खलु, तत्र परिवारः अस्ति इति सः लौकिकः विषयः नास्ति। वर्जने किं तत्र दलप्रयोजनमपि उच्यते। वर्जनार्थे परिशब्दस्य कर्मप्रवचनीय संज्ञा उच्यते। वर्जनमिति अर्थः नास्ति। इदानीं परि इति उपसर्गः अपि अस्ति। वृक्षं परिषिञ्चति, सेचनं करोति, परिषेचनं करोति,
इत्यर्थे परिषिञ्चति। अत्र परि इति उपसर्गः। परि इति वर्जनार्थे अव्ययं नास्ति। परिषिञ्चति इत्यस्य सर्वतः वृक्षं सिञ्चति इत्यर्थः। अत्र परि इति इत्यस्य उपसर्गत्वमस्ति। उपसर्गत्वमस्ति चेत् धातुना सह युज्यते, क्रियायोगः भवति। उपसर्गाः क्रियायोगे इति उक्तम्। उपसर्गः इत्युक्ते क्रियायाः सम्बन्धः अस्ति। तत्र अपहरेः संसारः इत्यत्र क्रियायाः सम्बन्धः नास्ति, परन्तु क्रिया इति अर्थः भासते। यतोहि वर्जयित्वा त्यक्त्वा इति अर्थः अस्ति, परन्तु क्रियायाः प्रयोगः नास्ति। केवलं स्वतन्त्रतया अप इति अव्ययस्य प्रयोगः विद्यते। अतः तत्र अपहरे संसारः परिहरे संसारः इत्यत्र अपपरियोः उपसर्गत्वं नास्ति। कर्मप्रवचनीयत्वं कर्मप्रवचनीयसंज्ञा विद्यते। अतः तत्र पञ्चमी विभक्तिर्भवति। अपहरेः संसारः परिहरेः संसारः एवं रूपेण वाक्यानि सिद्ध्यन्ति। अतः अपपरिवर्जने वर्जनार्थे एव अपपरियोः कर्मप्रवचनीयसंज्ञा भवति, अन्यस्मिन् अर्थे नास्ति। प्रवचनीयः नाम कः? नाम कः अत्र? किं प्रवचनं कर्म प्रवचनी? कर्म प्रोक्तवन्तः इत्यर्थः। कर्म उक्तवन्तः। कर्म इत्युक्ते क्रिया, क्रियाम् उक्तवन्तः। परन्तु क्रिया तु अत्र क्रियायाः प्रयोगः नास्ति, परन्तु क्रियां बोधयन्ति। इदानीम् अप इत्यस्य वर्जयित्वा इति अर्थः। एवम् इत्थं भूताख्यानम् इति एवं रूपेण भिन्नभिन्न क्रियाः उक्ताः, परन्तु क्रियावाचकं पदं तत्र न भवति। अतः कर्मप्रवचनीयाः इत्युक्ते क्रियां प्रोक्तवन्तः इत्यर्थः। इति कर्मप्रवचनीयाः इति सूत्रस्य व्याख्याने बालमनोरमायां लिखितमस्ति। तावलोकयितुं शक्नुवन्ति। धन्यवादः। एवमेव अपत्रिगर्तेभ्यः वृष्टो देवः त्रिगर्तदेशं वर्जयित्वा वरुणदेवः वृष्टवान् इत्यर्थः। परित्रिगर्तेभ्यः वृष्टो देवः त्रिगर्तदेशं वर्जयित्वा देवः वृष्टवान्। अत्र अपपरयोः समानार्थत्वम्। अप इत्यस्य परि इत्यस्य च त्यक्त्वा इत्येव अर्थः, वर्जयित्वा इत्येव अर्थः। अतः अप इत्यस्य भिन्नार्थः परि इत्यस्य भिन्नार्थः इति एवं नास्ति। इदानीं पञ्चम्यपाङ् परिभिः इति पूर्वमुक्तं, तत्र आङ् इति वर्तते। आङ् विषये इदानीं सूत्रमस्ति। आङ् मर्यादावचने, आङ् मर्यादावचने, आङ् मर्यादायाम् उक्तसंज्ञः स्यात् वचनग्रहणात् अभिविधौ अपि इति मूलम्। आङ् मर्यादावचने इति पदद्वयमस्ति। आङ् इति अत्र उपसर्गः नास्ति, अव्ययम्। स्वरादिनिपातम् अव्ययम् इति अस्ति। प्रादयः अपि निपाताः भवन्ति, प्रादयः उपसर्गाः भवन्ति, प्रादयः गतिसंज्ञकाः भवन्ति, प्रादयः नाम केचन कर्मप्रवचनीयाः भवन्ति। एवं रूपेण उपसर्गसमानशब्दाः ये सन्ति प्रादयः, तेषां भिन्नभिन्नव्यवहारः अस्ति। भिन्नभिन्नसन्दर्भे तेषां भिन्नं भिन्नं नाम भवति। क्रियायाः सम्बन्धः अस्ति चेत् उपसर्गः, क्रियायाः सम्बन्धः अस्ति चेत् गतिः, उपसर्गाः क्रियायोगे गतिश्च इति। स्वतन्त्रतया अस्ति चेत् पुनः निपातः, पुनः तस्य भिन्नभिन्नार्थे वर्जनं लक्षणाद्यर्थः अस्ति चेत् पुनः कर्मप्रवचनीय इति। एवं रूपेण सन्दर्भानुसारं प्रादीनाम् उपसर्गत्वं, गतित्वं, कर्मप्रवचनीयत्वं
इति भिन्नभिन्नार्थाः भवन्ति। मर्यादावचनं, मर्यादायाः वचनं, मर्यादावचनम् इति षष्ठी तत्पुरुषसमासः। तत्र मर्यादावचने इत्युक्ते मर्यादायाम् अभिविधौ च इत्यर्थः। वचनग्रहणात् अभिविधिः इत्यर्थः स्वीक्रियते। यतः आङ् इति अव्ययस्य व्यवहारे मर्यादा इत्यर्थः विद्यते, अभिविधिः इत्यर्थः विद्यते। अतः आङ्मर्यादावचने इत्यनेन आङ्मर्यादाभिविधि इत्यर्थः, आङ्मर्यादाभिविध्योः इति तात्पर्यम्। मर्यादा अपि स्वीक्रियते, अभिविधिः इत्यर्थः अपि स्वीक्रियते। का नाम मर्यादा? गृहं प्रति आगतस्य अतिथेः सम्माननं क्रियते चेत् मर्यादा वा इति चेत् अत्र मर्यादा नाम भिन्ना अस्ति। तेन विना मर्यादा, तेन विना मर्यादा, तेन सह अभिविधिः। तेन वस्तुना विना मर्यादा भवति, तेन वस्तुना सह अभिविधिः भवति इति मर्यादाभिविध्योः शब्दयोः अर्थः शास्त्रीयः एवं वर्तते। अतः सूत्रस्य अर्थः एवं भवति, आङ् मर्यादायाम् अभिविधौ च अर्थे कर्मप्रवचनीयः भवति। मर्यादार्थे अभिविध्यर्थे च यदि आङ् इति वर्तते तर्हि तस्य आङ् इत्यस्य कर्मप्रवचनीयसंज्ञा भवति इति आङ्मर्यादावचने इति सूत्रस्य अर्थः। उदाहरणं पश्यामः। पूर्वमेव मूले उक्तम् आमुक्तेः संसारः इति। इदानीं मुक्तिः इति वर्तते, संसारः इति पदद्वयं वर्तते। मुक्तिः इत्युक्ते मोक्षः, संसारः इति लौकिकप्रपञ्चः। तर्हि संसारः कियत्पर्यन्तं भवति इति चेत् अत्र आ इत्यनेन अव्ययेन नाम आङ् इत्यनेन मर्यादार्थः बोध्यते। मर्यादा नाम तेन विना, नाम मुक्तिं विना, मुक्त्या विना संसारः। मुक्तिः प्राप्यते, मोक्षः प्राप्यते चेत् संसारो न भवति। अतः मुक्तिं विना संसारः नाम मुक्तेः प्राक्तनवर्ती संसारः। मुक्तिः प्राप्ता तर्हि संसारः नास्ति, संसारादेव खलु मुक्तिः। अतः मुक्तेः संसारः नाम मुक्तिं विना, मोक्षं विना संसारस्य व्यवहारः इति अत्र आङ् इत्यस्य मर्यादार्थः विद्यते। यतोहि मुक्तिं विना संसारो भवति। अभिविधिः इत्यत्र आसकलात् ब्रह्म, आसकलात् ब्रह्म। ब्रह्म कुत्र वर्तते इत्युक्ते सकलपदार्थेषु वर्तते। अतः सकलपदार्थेन सह ब्रह्म, तत्र अस्मिन् पदार्थे ब्रह्म नास्ति, अस्मिन् पदार्थे ब्रह्म अस्ति एवं रूपेण वक्तुं न शक्यते। यतोहि सर्वत्र ब्रह्म विद्यते। तेन अत्र सकल इति सर्वपदार्थवाचकेन सकलशब्देन अथवा सकलशब्दार्थेन सह ब्रह्म, अतः तेन सह इत्यर्थः अस्ति। सर्वपदार्थेपि ब्रह्म विद्यते, अतः तेन सह अभिविधिः इत्यर्थः आ इत्यनेन बोध्यते। नाम सकलपदार्थम् अपि अभिव्याप्य अभिव्यापकरूपेण ब्रह्म वर्तते इति तात्पर्यम्। एवं आमुक्तेः संसारः आसकलाद् ब्रह्म इति वर्तते। अयं भेदः। आमुक्तेः संसारः इति तेन विना, आसकलाद् ब्रह्म इति अभिविधिः। अत्र स्पष्टतया भासते, क्वचित् अस्पष्टता अपि भवति, तत्र वक्तव्यं भवति मर्यादा वा अभिविधिर्वा इति। तदग्रे ज्ञायते। आपाटलिपुत्राद् वृष्टो देवः इति।
पाटलिपुत्रं विना पाटलिपुत्रे वृष्टिः न जाता, अन्यत्र वृष्टिः जाता, तदा मर्यादा। पाटलिपुत्रेण सह अपि यदि वृष्टिः तदापि पाटलिपुत्र इति वक्तुं शक्यते। अतः एतादृशसन्दर्भेषु सन्दर्भानुसारं वक्तव्यं भवति। कुमाराद् यशः पाणिनेः, कुमारेण सह अपि पाणिनेः यशः इति अत्र अभिविधिः। तेन सह कुमारं परित्यज्य पाणिनेः यशः इति नास्ति, कुमारेण सह एव इति। मथुरायाः वृष्टो देवः, अत्रापि एवमेव। मथुरायां वृष्टिः न जाता, मथुरां विना अन्यत्र वृष्टो देवः इत्यर्थः। हिमालयात् भारतदेशः, हिमालयेन सह भारतदेशः, हिमालयं परित्यज्य भारतदेशः नास्ति। अतः हिमालयेन सह इत्यर्थे हिमालयात् भारतदेशः अत्र अभिविध्यर्थे, हिमालयं स्वीकृत्यैव भारतदेशो भवति इति अत्र अभिविध्यर्थे विद्यते। सन्दर्भानुसारं मर्यादा वा अभिविधिः वा इति अस्माभिः ज्ञातव्यम्। अत्र आङ् इत्यस्य भिन्नभिन्नसन्दर्भेषु प्रयोगो भवति। यथा इदानीम् आङ्मर्यादावचने इति सूत्रेण मर्यादायाम् अभिविधौ च आङ् इत्यस्य कर्मप्रवचनीयत्वम् उक्तम्। अतः पञ्चम्यपाङ् परिभिः इति पञ्चमी अपि उक्ता। मुक्तेः संसारः इति पञ्चमी, सकलात् ब्रह्म इत्यत्रापि पञ्चमी। पुनः आङ् इत्यस्य उपसर्गत्वमपि अस्ति। यथा आगच्छति, पृच्छते, आयाति इत्यादिषु इत्यस्य उपसर्गत्वम् अस्ति। पुनः आङ् इत्यस्य गतिसंज्ञापि विद्यते, यतोहि गतिश्च इति उक्तम्। तत्र स्वरः गतिर्गतौ इति स्वरः विधीयते। अभ्यागच्छति, गतिर्गतौ, गतौ परे गतिः स्वरं प्राप्नोति, गतिर्गतौ इति। अतः गतिसंज्ञया स्वररूपकार्यम् उक्तम्। पुनः निपातः, आङ् इति निपातोऽपि विद्यते। निपात एका जनाङ् इति अस्ति। निपात एका जनाङ्, ईषदित्याद्यर्थे इति निपातः। अनाङ् इति उक्तं, तत्र आङ् इति न भवेत्, इति। परन्तु आङ् इत्यस्य ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित् इति भाष्यमस्ति। निपात एका जनाङ् इति सूत्रे भाष्ये ईषदर्थे क्रियायोगे, क्रियायोगे इति आगच्छति, मर्यादाभिविधौ च यः, मर्यादायाम् अभिविधौ च उक्तम्। एतम् आतं ङितं नाम एतेषु अर्थेषु आङ् इति वर्तते। अन्यत्र केवलम् एवं मन्यसे, एवं किल तत् इत्यादिषु केवलम् इत्यपि अव्ययमस्ति। इति स्वरप्रतिरूपकम् अव्ययमस्ति, आङ् इति अव्ययमस्ति। आङ् इति अव्ययं कीदृशम्? आङ् इति कर्मप्रवचनीयो भवति, आङ् इति उपसर्गो भवति, आङ् इति गतिः भवति, आङ् इति निपातः भवति। उष्णम् इति अस्ति। उष्णम् ओष्णं नाम किञ्चिदुष्णम्, ओष्णं कवोष्णं मन्दोष्णं कदुष्णं त्रिषु तद्वती इति। उष्णं नाम किञ्चिदुष्णम् इत्यर्थः। तर्हि आङ् इत्यस्य ईषदर्थे किञ्चिदर्थेऽपि प्रयोगो वर्तते। अतः आङ् इत्यस्य अव्ययस्य, आङ् इति शब्दस्य अनेके अर्थाः विद्यन्ते इत्यत्र एवं रूपेण दर्शितम्। तदेव अग्रे अस्ति। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोरङित्। आङ् इति ईषदर्थे विद्यते, क्रियायोगे विद्यते, मर्यादायां वर्तते, अभिविध्यर्थे च वर्तते। इत्यपि अस्ति। यतोहि व्यवहारे प्रयोगसन्दर्भे आङ् इति न भवति कुत्रापि। आगच्छति इति अस्ति, आङ्गच्छति इति अस्ति वा? कुत्रापि नास्ति। यदि ङकारः हलन्त्यम् इत्यनेन इत्संज्ञां प्राप्नोति,
तस्य लोपः इत्यनेन लोपो भवति। अतः सर्वत्रापि आ इत्येव दृश्यते। तर्हि कुत्र आङ् इति स्वीकर्तव्यं, कुत्र आ इति स्वीकर्तव्यम् इति संशये सति इयं कारिका अस्ति। ईषदर्थे क्रियायोगे मर्यादा अभिविधौ च यः आ विद्यते सः ङित् नाम आङ् इत्यर्थः। वाक्यस्मरणयोः अङित्, वाक्ये स्मरणार्थे च केवलम् आ इत्यर्थः। आ इत्यपि अव्ययमस्ति, स्वरादिनिपातम् अव्ययम् इति अव्ययं भवति। स्वरादिगणे ये शब्दाः सन्ति तेपि अव्ययसंज्ञां प्राप्नुवन्ति। अतः आ इति अव्ययं भवति, आङ् इति उपसर्गः भवति, गतिः भवति, कर्मप्रवचनीयः भवति, तत्पूर्वमुक्तं। तत्र वाक्ये स्मरणे च आ एवं नु मन्यसे, आ एवं किल तत् इति एवं रूपेण स्मरणार्थे पुनः वाक्यार्थे भवान् एवं चिन्तितवान् वा इत्यर्थे। आ एवं किल तत्, ओ एवं खलु तत्, एवं रूपेण भिन्न भिन्न भावार्थं बोधयति आ इति अव्ययम्। अतः वाक्ये स्मरणार्थे च आ इति अव्ययम्। ईषदर्थे क्रियायोगे मर्यादायाम् अभिविधौ च अर्थे आङ् इति अव्ययम् इति। कुत्र आङ् इति प्रयोक्तव्यं, कुत्र आ इति प्रयोक्तव्यम् इत्यस्य भेदः उक्तः। तत्र इति क्रमात् प्रयुञ्जानो राजनीतिं चतुर्विधाम् आतीर्थात् प्रतीघातम् आतीर्थात् अप्रतीघातं सतस्याः फलमानशेति रघुवंशे आतीर्थात् इति उक्तम्। तीर्थपर्यन्तम् अत्र आहिमालयात् इति उक्तं खलु। हिमालयपर्यन्तं, पर्यन्तमिति चेत् तेन सह वा तेन विना वा इति पुनः सन्देहो भवति। तत् सन्दर्भानुसारं वक्तव्यं भवति। एवमेव रेखामात्रमपि क्षुण्णाद् आमनोर्वर्त्मनः पदं न व्यतीयुः प्रजास्तस्य नियन्तुर्नेमिवृत्तयः इति वर्तते। आमनोः इति नाम मनुम् अभिव्याप्य इति, मनुं स्वीकृत्य इति अभिविध्यर्थे। रघुवंशे अन्यत्र अन्यत्र काव्येषु वयम् उदाहरणानि द्रष्टुं शक्नुमः। क्वचित् मर्यादायां, क्वचित् अभिविधौ आङ् इत्यस्य प्रयोगं वयं द्रष्टुं शक्नुमः। एवञ्च अपपरिवर्जने आङ् मर्यादा वचने इति सूत्रद्वयेन। महोदय, पूर्वस्मिन् सूत्रस्य एका जिज्ञासा वर्तते। कुत्र पृच्छतु। कृपया तस्य वृत्तिम् एकवारं प्रदर्शयतु। तत्रैव अस्ति। कुत्र? आमाम्, अहं वदामि। कस्मिन् सूत्रे? अधुना एव यत् सूत्रं भवत्या पाठितम्। एतद् वा? न, एतस्य पूर्वं यत् सूत्रमासीत्। पञ्चम्यपाङ् परिभिः वा? आम्, अत्र लक्षणादौ तु हरिं परि एतस्य अर्थं नावगतम्। एतत् द्वितीयप्रकरणे आगच्छति, अतः अत्र न उक्तवान् विशिष्य। अस्तु महोदय। परिशब्दस्य बहवः अर्थाः सन्ति। अत्र पञ्चमी प्रकरणे अपपरिवर्जने इति उक्तं खलु। अत्र परिशब्दः अस्ति। परिशब्दस्य कः अर्थः इति चेत् वर्जनम् इत्यर्थः। वर्जने इति उक्तं खलु। वर्जने अर्थे परिशब्दः भवति चेत् तस्य कर्मप्रवचनीयसंज्ञा भवति इत्यर्थः। अत्र परिशब्दस्य वर्जनम् इत्यर्थः। द्वितीयप्रकरणे अस्ति लक्षणेत्थं भूताख्यान भागवीप्सासु प्रतिपरि अनवः इति सूत्रमस्ति द्वितीयविभक्तिप्रकरणे। तत्र परिलक्षणार्थे अस्ति वा? तत्र परिशब्दस्य लक्षणम्, इत्थं भूताख्यानं,
भागः, वीप्सा एते अर्थाः सन्ति। ते अर्थाः द्वितीयप्रकरणे यदा महोदय पाठयिष्यति तदा भवन्तः सम्यक्। आमाम् अस्तु अस्तु अतः अत्र विशिष्य न उक्तवान्। अत्र केवलं अवगतम् अधुना। केवलं वर्जनमिति अर्थः अत्र आवश्यकः। लक्षणाद्यर्थः अस्ति चेत् द्वितीया भवति, कर्मप्रवचनी युक्ते द्वितीया इति भवति। अतः हरिं परि इति द्वितीया भवति। लक्षणाद्यर्थः नास्ति, वर्जनमित्यर्थः अस्ति चेत् पञ्चम्यपां परिभिः इति पञ्चमी। अतः परिहरेः इति जातं। हरेः इति पञ्चमी। परिहरेः संसारः, हरिं वर्जयित्वा संसारः इत्यर्थः। अवगतं वा? एवञ्च अपपरिवर्जने आङ्मर्यादावचने इति सूत्रद्वयमुक्तं कर्मप्रवचनीयसंज्ञानिमित्तं। पञ्चम्यपां परिभिः इति सूत्रेण अपपरियोः आङ् इत्यस्य च कर्मप्रवचनीय योगे पञ्चमी। अतः आमुक्तेः संसारः, आसकलात् ब्रह्म इति आङ् इत्यस्य, अपहरेः संसारः, परिहरेः संसारः इति अपपरियोः उदाहरणानि उक्तानि। इदानीं तस्यामेव शृङ्खलायां कर्मप्रवचनीयसंज्ञाविधायकम् अन्यत् सूत्रं प्रतिः प्रतिनिधिः प्रतिदानयोः इति। प्रतिः प्रतिनिधिः प्रतिदानयोः। प्रतिनिधिः इति सब्स्टिट्यूट् इति वयं वदामः, रेप्रेजेंटेटिव् इति वा वदामः। प्रतिदानम् इति रिप्लेस्, तस्य स्थाने दीयते, तत् प्रतिदानं। तदेव दीयते न, अन्यत् तस्य स्थाने अन्यत् दीयते, तर्हि प्रतिदानं। प्रतिनिधि प्रतिदानयोः, प्रतिनिधिश्च प्रतिदानञ्च प्रतिनिधि प्रतिदाने तयोः इति द्वन्द्वसमासः। प्रतिः इति प्रतीति अव्ययं, प्रतीति उपसर्गः अस्ति, प्रतीति अव्ययमस्ति। अत्र प्रतीति कर्मप्रवचनीयः भवति। प्रतिनिधि प्रतिदानयोः अर्थयोः प्रतिशब्दस्य कर्मप्रवचनीयसंज्ञा भवति। अतः एतयोः अर्थयोः प्रतिः उक्तसंज्ञः स्यात् इति सूत्रस्य वृत्तिः लिखिता कौमुद्याम्। एतयोः अर्थयोः इत्युक्ते प्रतिनिधि प्रतिदानयोः अर्थयोः प्रतिः उक्तसंज्ञः स्यात्। प्रतिः इति कर्मप्रवचनीयसंज्ञां प्राप्नोति इति तात्पर्यम्। अतः प्रतिशब्दस्य कर्मप्रवचनीयसंज्ञा अस्ति। कर्मप्रवचनीयसंज्ञा अस्ति चेत् का विभक्तिः इति अग्रे उच्यते। अत्र प्रतिः इति संज्ञिवाचकं पदं, कर्मप्रवचनीयः इति अधिकारः अस्ति, अतः कर्मप्रवचनीयसंज्ञा। प्रतिनिधिः इत्युक्ते सदृशः, प्रतिदानम् इत्यस्य दत्तस्य प्रतिनिर्यातनं, यत् दत्तमस्ति तस्य स्थाने अन्यत् पुनः दीयते, निर्यातनं क्रियते, तर्हि तस्य प्रतिदानम् इति व्यवहारः। उदाहरणेन वयम् अवगन्तुं शक्नुमः। इदानीं प्रतिनिधि प्रतिदानयोः अर्थयोः प्रतिशब्दस्य कर्मप्रवचनसंज्ञा भवति इति उक्तम्। कर्मप्रवचनसंज्ञा भवति चेत् का विभक्तिः इति चेत् अनेन सूत्रेण प्रतिनिधि प्रतिदाने च यस्मात् अत्र कर्मप्रवचनीयैः योगे पञ्चमी स्यात् इति उक्तम्। अत्र कर्मप्रवचनीयैः योगे, अत्र नाम प्रतिनिधि प्रतिदाने अर्थे कर्मप्रवचनीयैः नाम प्रतिशब्देन सह सम्बन्धे पञ्चमी भवति इत्यर्थः। उदाहरणं प्रद्युम्नः कृष्णात् प्रति तिलेभ्यः प्रति यच्छति माशान् इति उदाहरणद्वयम्।
एकं प्रतिनिध्यर्थे उदाहरणम्, अपरं प्रतिदानार्थे उदाहरणम्। अत्र प्रतिनिधिप्रतिदाने च यस्मादिति त्रीणि पदानि सन्ति। प्रतिनिधिश्च प्रतिदानञ्च प्रतिनिधिप्रतिदाने इति। यस्मादिति षष्ठ्यर्थे पञ्चमी, नाम यत्सम्बन्धिनी प्रतिनिधिप्रतिदाने च वर्तेते तस्मात् कर्मप्रवचनीययुक्तात् पञ्चमी भवति इति सूत्रस्य अर्थः। यस्य, यस्मादित्यस्य यस्य इत्यर्थः। यत्सम्बन्धिनी, यतोहि यस्मात् विभक्तिः खलु, अतः पञ्चमी उक्ता, परन्तु यत्सम्बन्धिनी इति वक्तव्यम्। अर्थः एवं वक्तव्यः, यत्सम्बन्धिनी प्रतिनिधिप्रतिदाने च वर्तेते तस्मात् कर्मप्रवचनीययुक्तात् पञ्चमी विभक्तिर्भवति इति। उदाहरणं पश्यामः, ज्ञायते। इदानीं प्रतिशब्दस्य प्रतिनिधिः इत्यर्थः, सदृशः इत्यर्थः। उदाहरणं किं? प्रद्युम्नः कृष्णात् प्रति। प्रद्युम्नः कृष्णस्य प्रतिनिधिः इत्यर्थः। नाम कृष्णेन युद्धे गन्तव्यमासीत्, केनापि कारणेन सः गन्तुं न शक्तवान्, तर्हि प्रद्युम्नं प्रेषितवान्। तर्हि प्रद्युम्नः इदानीं कृष्णसदृशः, नाम युद्धे तस्य स्थानं प्राप्तवान्। तेन आगन्तव्यमासीत् कृष्णेन, परन्तु सः आगन्तुं न शक्तवान्, तर्हि प्रतिनिधिं प्रेषयति। प्रतिनिधिः इत्यस्य तदेव खलु सदृशः, तत्सदृशः। तर्हि प्रद्युम्नः इदानीं कृष्णसदृशः, अत एव युद्धादौ प्रद्युम्नः कृष्णनिरूपितसादृश्यवान् इत्यर्थः इति लिखितम्। नाम प्रद्युम्नः कृष्णात् प्रति इत्युक्ते प्रद्युम्नः कृष्णस्य प्रतिनिधिः इत्यर्थः। प्रतिनिध्यर्थे प्रति इति शब्दस्य प्रयोगः अस्ति। कर्मप्रवचने संज्ञा भवति तस्य। कर्मप्रवचनीययुक्ते, यतोहि प्रतिनिधिः इत्यर्थः बोध्यते। कस्य प्रतिनिधिः इति प्रश्नो भवति। प्रतिनिधिः तु प्रद्युम्नः, कस्य प्रतिनिधिः? कृष्णस्य। अतः कृष्णशब्दस्य कर्मप्रवचनीययुक्ते पञ्चमी भवति। कृष्णात् प्रति इति भवति। कृष्णात् प्रति प्रद्युम्नः, नाम कृष्णस्य प्रतिनिधिः प्रद्युम्नः इत्यर्थः। अत्र प्रतिनिध्यर्थः प्रति इति अव्ययेन बोध्यते। महोदय, हाँ, सन्देहः, क्षम्यतां। हाँ, कर्मप्रवचनीयः चेत् द्वितीया द्वितीया प्रकरणे द्वितीया उक्ता, अत्र पञ्चमी अपि उच्यते अस्मिन् अर्थे। द्वितीया वा पञ्चमी वा वक्तुं शक्यते वा कर्मप्रवचनीय? न, सर्वत्र न। इदानीं प्रतिनिधिप्रतिदानयोः इति सूत्रं खलु। प्रतिनिध्यर्थः प्रतिदानार्थः यदि अस्ति, प्रतिशब्दस्य प्रयोगः अस्ति चेत् पञ्चमी एव, द्वितीया नास्ति। अत्र कर्मप्रवचनीय अर्थे कर्मप्रवचनीय संज्ञा अस्ति चेत् सत्यं, कर्मप्रवचनीय संज्ञा अस्ति चेत् सर्वत्र द्वितीया इति नास्ति। कर्मप्रवचनीय संज्ञा अस्ति चेत् द्वितीया अपि भवति, कर्मप्रवचनीय संज्ञा अस्ति चेत् पञ्चमी अपि भवति, कर्मप्रवचनीय संज्ञा अस्ति अग्रे सप्तमी अपि भवति। अग्रे सप्तमी प्रकरणे अपि वदामः। अस्तु, धन्यवादः। अतः कर्मप्रवचनीय संज्ञा कस्य शब्दस्य कस्मिन् अर्थे अस्ति इति इम्पोर्टेण्ट्, तद् मुख्यम्। प्रतिनिधिः इत्यर्थे प्रतिशब्दस्य यदि कर्मप्रवचनीय संज्ञा अस्ति, तर्हि प्रतिनिधिप्रतिदाने च यस्मादिति सूत्रेण पञ्चमी एव। तत्र अपपरिवर्जने इत्यत्र वर्जनम् इत्यर्थः यदि परिशब्दस्य अस्ति, तर्हि पञ्चम्यपाङ् परिभिः इति पञ्चमी एव। यदि परिशब्दस्य लक्षणाद्यर्थः अस्ति, तर्हि कर्मप्रवचनीयुक्ते द्वितीया भवति। अतः कः शब्दः अस्ति, सः शब्दः कस्मिन् अर्थे अस्ति इत्यपि मुख्यम्। तदनुसारं पञ्चमी वा द्वितीया वा सप्तमी वा कर्मप्रवचनीयुक्ते एताः तिस्रः एव विभक्तयः, सर्वाः विभक्तयः न भवन्ति।
द्वितीया पंचमी सप्तमी च। द्वितीया प्रकरणं बृहदस्ति, पंचमी किञ्चित्, सप्तमी तु अधिका नास्ति एव। इदानीं प्रतिदानम् इति द्वितीयः अर्थः। प्रतिदानम् इत्युक्ते स्वीकृतस्य पुनः अर्पणं, यत् ऋणत्वेन स्वीकृतं तद् अर्पणीयं खलु। यः दत्तवान् तस्मै पुनः दातव्यं, तदेव प्रतिदानं भवति। स्वीकृतं चेत् पुनः तस्मै दातव्यं, तर्हि तदेव भवति प्रतिदानं। किं तिलेभ्यः प्रति माशान् यच्छति इति, नाम तिलान् सः स्वीकृतवान्, परन्तु इदानीं तिलान् सः दातुं न शक्नोति, तर्हि माशान् यच्छति। तिलों के बदले में उड़ीद देता है, तिलानां स्थाने माशान् ददाति इत्यर्थः। तिलान् सः स्वीकृतवान् आसीत्, तस्य सविधे तिलाः नासन्, इदानीं तिलान् अर्पयितुं न शक्नोति, तस्य सविधे माशाः सन्ति, तर्हि माशान् ददाति। अतः तिलेभ्यः माशान् प्रति यच्छति इत्युक्ते तिलेभ्यः प्रति माशान् यच्छति, नाम तिलाः स्वीकृताः, तर्हि तिलानां स्थाने माशान् प्रत्यर्पयति इत्यर्थः। तर्हि तत्र इक्वल् समानं जातं। तिलाः स्वीकृताः, माशाः दत्ताः, तर्हि तत्र ऋणं समाप्तं। तदेव उच्यते, ऋणत्वेन गृहीतान् तिलान् माशत्वेन रूपेण प्रत्यर्पयति इत्यर्थः। तिलान् स्वीकृतवान् आसीत् ऋणत्वेन, यदा माशाः आगताः तर्हि माशान् दत्तवान्। कस्यचित् कृषकस्य सविधे तिलाः भवन्ति, कस्यचित् कृषकस्य सविधे माशाः भवन्ति, परस्परं स्वीकुर्वन्ति, तथा। अतः तिलेभ्यः प्रति माशान् यच्छति, तिलानां स्थाने माशान् यच्छति इत्यर्थः। तिलेभ्यः प्रति माशान् यच्छति। अतः अत्र प्रतिशब्दस्य प्रतिदानम् इत्यर्थः भासते। अतः प्रतिशब्दस्य प्रतिनिधिप्रतिदानयोः इति सूत्रेण कर्मप्रोचनीयसंज्ञा भवति। कर्मप्रोचनीययुक्ते प्रतिनिधिप्रतिदाने च यस्मात् इति सूत्रेण पंचमी भवति। अतः तिलेभ्यः प्रति माशान् यच्छति। एवं विपरीततया अपि वक्तुं शक्यते, माशेभ्यः प्रति तिलान् यच्छति। विवक्षानुसारं माशाः स्वीकृताः, माशानां स्थाने तिलान् यच्छति, तर्हि माशेभ्यः प्रति तिलान् यच्छति इत्यपि प्रयोगः शक्यते सन्दर्भानुसारम्। अभिमन्युः अर्जुनात् प्रति, नाम अभिमन्युः अर्जुनस्य प्रतिनिधिः इत्यर्थः। धान्यात् प्रति धनं यच्छति, नाम प्रतिदानं, धान्यस्य स्थाने धनं यच्छति। धान्यं नास्ति तर्हि धनं यच्छति। पुत्रः पितुः प्रति, पुत्रः पितुः प्रतिनिधिः, पिता इदानीं गन्तुं न शक्नोति, तर्हि पुत्रः गच्छति, तदा प्रतिनिधिः। शाकात् प्रति धान्यं ददाति, शाकस्य स्थाने धान्यं ददाति। शाकं नास्ति तर्हि धान्यं यत्किमपि अस्ति तद् ददाति। एवं रूपेण प्रतिनिध्यर्थे प्रतिदाने च अर्थे प्रति इति अव्ययस्य प्रयोगः स्यात्, तदा तद्युक्ते पंचमी भवति। पितुः धान्यात् अर्जुनात् शाकात् एवं रूपेण पंचमी विभक्ति सर्वत्र भवति इति तात्पर्यम्। अवगतं वा? कोऽपि सन्देहः अस्ति? न महोदय। महोदय, धान्यात् धान्यं यच्छति एतस्य वाक्यस्य अर्थं किमस्ति? अर्थः धान्यं ददाति इति वा? शाकात् प्रति धान्यात् प्रति धनं यच्छति। धान्यस्य स्थाने धनं यच्छति, नाम धान्यं स्वीकृतवान् आसीत्, धान्यं दातुं न शक्नोति, तर्हि धनं ददाति। धान के बदले में
धन देता है, धान देना था, धान्य देना था, नहीं दे पा रहा है तो धन देता है, पैसा देता है। तर्हि धान्यस्य स्थाने धनं ददाति। वयं तु इदानीं तथैव कुर्मः खलु, यतोहि अस्माकं सविधे धान्यं न भवति, धनं भवति, तर्हि धनं दत्वा स्वीकुर्मः। तथा अस्तु अस्तु आदानं प्रदानं तदेव प्रतिदानं, दानं प्रतिदानम् इति। तथा यथा तिलेभ्यः प्रति माशान् यच्छति तद्वत्, तिलाः स्वीकृताः तिलान् दातुं न शक्नोति तर्हि माशान् यच्छति। तथैव धान्यं स्वीकृतं, धान्यं दातुं न शक्नोति तर्हि धनं ददाति। धान्यस्य स्थाने धनं ददाति, तद्वत् शाकस्य स्थाने धान्यं ददाति। एवं रूपेण भिन्नभिन्नसन्दर्भे एतादृशवाक्यानि भवन्ति। अवगतं वा? आम् अवगतं महोदय, धन्यवादः। ओके। अग्रे अकर्तर्णे पञ्चमी इति सूत्रमस्ति, तत् किञ्चित् अग्रिमसप्ताहे वयं पश्यामः। अस्तु महोदय। कोष्टकमेकं प्रेषितमस्ति, तत् पश्यन्तः सन्ति खलु, पठन्तः सन्ति कोष्टकं? कोष्टकं कोष्टकं दृष्टम्। पञ्चमी एव, पञ्चमी प्रकरणं, पञ्चमी कोष्टकं विस्तारतया नास्ति महोदय भवतः। एतत् पवर् पायिण्ट् द्रष्टुं शक्नोति वा भवान्? तत् प्रेषयामि। इदानीं समाप्यते खलु, पञ्चमी प्रकरणं यदा समाप्यते तदा अहं प्रेषयामि, PDF प्रेषयामि। तदस्ति, पञ्चमी प्रकरणं समाप्य प्रेषयामि इति तथैव स्थापितवान्। इदानीं पञ्चमी प्रकरणम् इदानीम् अचिरादेव समाप्यते, तदा अहं प्रेषयामि।